ओम रे श्री बाबानगर चिंतामणी पाशनातीतंकराय धरणेन्द्रयक्ष पद्मावती देवी सहिताय नमः. जिनसेनाचार्यकृत जिनसहस्रनाम स्तोत्र 4ನೇಯ ಅಧ್ಯಾಯ. महाशोकध्वजो शोकः कः स्रष्टा पद्मविष्टरः पद्मेशः पद्मसम्भूति पद्मनाभिरनुत्तरः पद्मयोनिर्जगद्योनिर्नृत्यः स्तुत्यः स्तुतीश्वरः स्तवनारो ऋषिकेशो जितजयकृतक्रियः गणादीपो गणज्येष्ठो गण्यः पुण्यो गणाग्रणिः गुणाकारो गुणाम्बोधिर्गुणज्ञो गुणनायकः गुणाधारी गुणच्छेदी निर्गुणः पुण्यगिर्गुणः शरण्यः पुण्यवाक्पोतो वरण्यः पुण्यनायकः अगण्यः पुण्यदिर्गुण्यः पुण्यकृत्पुण्यशासनः धर्मारामो गुणाग्रामः पुण्यनिरोधकः पापापेतो विपापात्मा विपात्मा वीतकल्मषः निर्द्वन्द्वो निर्मदः शान्तो निर्मोहो निरुपद्रवः निर्निमेषो निराहारो निष्क्रियो निरुपप्लवः निष्कलङ्को निरस्तैना निर्दूताङ्गो निराश्रवः विशालो विफुलज्योतिर् अतुलो चिन्तवैभवः सुसंवृतः सुगुप्तात्मा सुभृत् सुनयतत्त्ववित् एकविद्यो महाविद्यो मुनिः परिरूढः पतिः दिशो विद्यानिधि साक्षी विनेता विहतान्तकः पिता पितामहः पाता पवित्रः पावनो गतिः त्राता विश्ववरो वर्यो वरदः परमः पुमान् कविः पुराणपुरुषो वर्ष्यान् ऋषभः पुरुः प्रतिष्ठा प्रसवो हेतुर्भुवनैकपितामहः इति महाशोक ಧ್ವಜಾದಿಶತಂ. ಎಲ್ಲರೂ ಲೈಕ್ ಮಾಡಿ, ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ.